भक्तों, अगर आपकी जेब हमेशा खाली रहती है, पैसा आता है लेकिन टिकता नहीं है, तो समझ लीजिए कहीं ना कहीं मां लक्ष्मी आपसे नाराज हो गई हैं। लेकिन घबराइए मत, आज मैं आपसे वादा करता हूं ऐसा लक्ष्मी मंत्र जो न सिर्फ आपको मां लक्ष्मी की कृपा दिलाएगा बल्कि आपको गरीबी से उठाकर अमीरी की ऊंचाइयों तक पहुंचाएगा। भक्तों, ये कोई आम मंत्र नहीं है, ये एक गुप्त सिद्ध लक्ष्मी मंत्र है जो हजारों साल से सिर्फ चुनिंदा लोगों को पता था। जिसने भी इस मंत्र को सिर्फ एक बार मोबाइल पर चला दिया, उसके जीवन में गुप्त धन प्रकट हुआ है। झूमते हुए नोट, तिजोरी खुलती है तो धन ही धन दिखता है। तो चलिए भक्तों, अगर सच में धनी बनना है, अनदेखा ना करें, तो चलिए शुरू करते हैं। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी चंद्र सहोदराय श्री सौमांगल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी चंद्र सहोदराय श्री सौमांगल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी चंद्र सहोदराय श्री सौमांगल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी चंद्र सहोदराय श्री सौमांगल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी चंद्र सहोदराय श्री सौमांगल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी चंद्र सहोदराय श्री सौमांगल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी चंद्र सहोदराय श्री सौमांगल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी चंद्र सहोदराय श्री सौमांगल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी चंद्र सहोदराय श्री सौमांगल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी चंद्र सहोदराय श्री सौमांगल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी चंद्र सहोदराय श्री सौमांगल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी चंद्र सहोदराय श्री सौमांगल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगत जननी नमो नारायणी। चन्द्रसहोदराय श्री सौमाङ्गल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगतजननी नमो नारायणी। चन्द्रसहोदराय श्री सौमाङ्गल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगतजननी नमो नारायणी। चन्द्रसहोदराय श्री सौमाङ्गल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगतजननी नमो नारायणी। चन्द्रसहोदराय श्री सौमाङ्गल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगतजननी नमो नारायणी। चन्द्रसहोदराय श्री सौमाङ्गल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगतजननी नमो नारायणी। चन्द्रसहोदराय श्री सौमाङ्गल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगतजननी नमो नारायणी। चन्द्रसहोदराय श्री सौमाङ्गल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगतजननी नमो नारायणी। चन्द्रसहोदराय श्री सौमाङ्गल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगतजननी नमो नारायणी। चन्द्रसहोदराय श्री सौमाङ्गल्य देवी धनं देहि च नमस्कृतम्। अस्य श्री महालक्ष्मी जगतजननी नमो नारायणी। चन्द्रसहोदराय श्री सौमाङ्गल्य देवी।